ॐ नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरे परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। अथ एकोनत्रिंशोऽध्यायः। प्राचीनबर्हिरुवाच भगवंस्ते वचोऽस्माभिर्न सम्यगवगम्यते कवयस्तद्विजानन्ति न वयं कर्ममोहिताः। नारद उवाच पुरुषं पुरञ्जनं विद्यात् यद्यन्यक्तात्मनः पुरम् एकदद्वित्रिचतुष्पादं बहुपादमपादकम् यो विज्ञातार्थस्तस्य पुरुषस्य सखेश्वरः यन्न विज्ञायते पुंभिर्नामभिर्वा क्रियागुणैः। यदा जगृक्षन् पुरुषः कार्त्स्नेन प्रकृतिर्गुणान् नवद्वारं द्विवस्ताङ्घ्रि तत्रामनुतसाध्विति। बुद्धिं तु प्रमदां विद्यान् ममाहमिति यत् कृतं यामधिष्ठाय देस्मिन् पुमान् भुङ्क्ते क्षभिर्गुणान्। सखाय इन्द्रियगणा ज्ञानं कर्म च यत् कृतं शक्यस्तद्वृत्तयः प्राणः पञ्चवृत्तिर्यथोरगः। बृहद्बलं मनोविद्या दुभयेन्द्रियनायकं पञ्चालः पञ्चविषया यन्मध्ये नवखं पुरम् अक्षणे नासिके कर्णौ मुखं शिश्नाबुधाविति द्वे द्वारो बहिर्याति यस्तदिन्द्रियसंयुतः। अक्षणे नासिके आस्य मिति पञ्चपुरः कृताः दक्षिणः कर्ण उत्तरा चोत्तरः स्मृतः पश्चिमे इत्यथो द्वारौ गुदं शिश्नामिहोच्यते खद्योताभिमुखिर्चात्रे नेत्रे एकत्र निर्मिते। पश्चिमे इत्यथो द्वारौ गुदं शिश्नामिहोच्यते खद्योताभिर्मुखी चात्रे नेत्रे एकत्र निर्मिते। रूपं विभ्राजितं ताभ्यां विचष्टे चक्षुषेश्वरः नलिनी नालिनी नासे गन्धः सौरभ उच्यते। घ्राणो वधूतो मुख्यास्यं विपणो वाग्रः सविद्रसः आपणो व्यवहारोऽत्र चित्रमन्दो बहूदनं। पितृहुर्दक्षिणः कर्णः उत्तरो देवहुः स्मृतः प्रवृत्तिं च निवृत्तिं च शास्त्रं पञ्चालसङ्गीतं। पितृयानं देवयानं श्रोत्राश्रोताधराद् व्रजते आसुरी मेढमर्वाग्द्वार व्यवायो ग्रामीणां रतिः उपस्थो दुर्मदः प्रोक्तो निरतिर्गुद उच्यते वैशसं नरकं पायुर्लुब्धकोन्दौ तु मे शृणु अष्टपादौ पुमांस्ताभ्यां युक्तो याति करोति च अन्तःपुरं च हृदयं विशुचिर्मन उच्यते तत्र मोहं प्रसादं वा हर्षं प्राप्नोति तद्गुणैः। यथा यथा विक्रियते गुणाक्तो विकरोति वा तथा तथोपद्रष्टात्मा तद्वृत्तिरनुकार्यते। देहो रतस्त्विन्द्रियाश्वः संवत्सरयो गतिः द्विकर्म चक्रस्त्रिगुणः ध्वज पञ्चाशु बन्धुरः मनोरश्मिर्बुद्धिसूतो हृन्नीडो द्वन्द्वकुवरः पंचेन्द्रियार्थप्रक्षेपः सप्तधातुवरूथकः आकोतिर्विक्रमो बाह्यो मृगतृष्णां प्रधावति एकादशेन्द्रियचमोः पञ्चसूना विनोदकृतैः संवत्सरश्चण्डवेगः कालो येनोपलक्षितः तस्या हानीय गन्धर्वात् गन्धर्व्यो रात्रयः स्मृताः अरन्त्यायो परिक्रान्त्या षष्ट्युत्तरशतत्रयं कालकन्या जरा साक्षात् लोकस्तां नाभिनन्दति श्वसारं जग्रे मृत्युः
क्षयाय यवनेश्वरः आदयो व्याधयस्तस्य शयेनिका यवनाश्चराः भूतोपसर्गासुरयः प्रज्वारो द्विविधो ज्वरः एवं बहुविधिर्दुःखैर्दैवभूतात्मसम्भवैः क्लिश्यमाना शतं वर्षं देहे देहि तमोवृतः प्राणेन्द्रियमनोधर्मा नात्मन्यध्यस्य निर्गुणः शेते कामलवान् ध्यायन् ममाहमिति कर्म कृते यदात्मानमभिज्ञाय भगवन्तं परं गुरुं पुरुषस्तु विसज्जेत गुणेषु प्रकृतेष्वदृग् गुणाभिमानी यः तदा कर्माणि कुरुते वशः शुक्लं कृष्णं लोहितं वा यथा कर्मा विजायते शुक्लात् प्रकाशवैष्णाल् लोकानाप्नोति कर्हिचित् दुःखोदर्कन क्रियायाशां तमसोकुत्कटान् क्वचित् क्वचित् पुमान् क्वचित् स्त्री क्वचिन्नो भयमन्दधीः देवो मनुष्यतिर्यज्ञा यथा कर्मगुणं भव च्युत्परीतो यथा दीनः सारमेयो गृहं गृहं चरन् विन्दति यत्तिष्ठं दण्डमोदनमेव वा तथा कामस्य जीव उच्चावच पथा भ्रमन् उपर्यतो वा मध्ये वा याति तिष्ठं प्रिया प्रियं दुःखेष्वेकतरेणापि दैवभूतात्महेतुषु जीवस्य न व्यवच्छेदः स्याच्चेत् तत्तत् प्रतिक्रिया यथा हि पुरुषो भारं शिरसा गुरुमुद्वहन् तं स्कन्देन साधत्ते तथा सर्वा प्रतिक्रियाः नैकान्ततः प्रतीकारः कर्मणां कर्म केवलं द्वयं ह्यविद्योपसृतं स्वप्ने स्वप्न इवा नघ अर्थे ह्यविद्यमानेऽपि संसृतिर्न निवर्तते मनसा लिङ्गरूपेण स्वप्ने विचरतो यथा अथात्मनोऽर्थभूतस्य यतो नर्थ परम्परा सम्प्रतिस्तद्व्यवच्छेदो भक्त्या परमया गुरौ वासुदेवे भगवति भक्तियोगस्य माहितः सदृचीनेन वैराग्यं ज्ञानं च जनयिष्यति शोचिरादेव राजर्षे स्यादच्युतकथाश्रयः शृण्वतः श्रद्धानस्य नित्यदा स्यादधीयतः यत्र भागवता राजन् साधवोऽपि सदाशयाः भगवद्गुणानुकथनं श्रवणव्यग्रचेतसः तस्मिन् महन्मुखरिता मधुभिच्चरित्र पीयूषशेषसरित परितः ताये पिबन्त्यभितृशो नृपगाढकर्णैस्तान्न पृशन्त्य सनत्रिड भयशोकमोहा एतैरूपधृतो नित्यं जीवलोकस्वभावजैः न करोति हरिर्नूनं कथामृतनिधो रतिं प्रजापतिपते साक्षात् भगवान् गिरीशो मनुः दक्षादय प्रजाध्यक्षा नैष्टिकाः सनकादयः मरीचिरत्र्यङ्गिरसौ पुलस्त्य पुलः क्रतुः भृगुर्वसिष्ठ इत्येते मदन्ता ब्रह्मवादिनः अद्यापि वाचस्पतयस्तपो विद्यासमाधिभिः पश्यन्तोऽपि न पश्यन्ति पश्यन्तं परमेश्वरं शब्दब्रह्मणि दुष्पारे चरन्त उरुविस्तरे मन्त्रलिङ्गैर्व्यवच्छिन्नं भजन्तो न विदो परं यदा यमनुगृह्णाति भगवानात्मभावितः स जहाति मतिं लोके वेदे च परिनिष्ठितां तस्मात् कर्मसु वरिष्मन् न ज्ञानादर्थकाशिषु मार्थदृष्टिं कृता श्रोत्रस पर्चिष्वस्पृष्टवस्तुषु स्वं लोकं न विदुस्ते वै यत्र देवो जनार्दनः आहुर्धूम्रधियो वेदं सकर्मकमतद्विदः आस्तेर्यादर्वहिपागग्रै क्रार्ष्णेन क्षितिमण्डलं स्तब्धो प्रियद्वधान्मानि कर्म नावैष्यत परं तत्कर्म हरितोषं यत सा विद्या तन्मतिर्यया
हरिर्देयभृतामात्मा स्वयं प्रकृतिरीश्वरः तत्पादमूलं शरणं यतक्षेमो नृणामिव सवे प्रियतमश्चात्मा यतो न भयमन्वपि इति वेदसवे विद्वान् यो विद्वान् स गुरुर्हरिः नारद उवाच प्रश्न एवं हि संच्छिन्नो भवतः पुरुषर्षभ अत्र मे वदतो गुह्यं निशामय सुनिश्चितं क्षुद्रञ्चरं सुमनसां शरणे मिथितु वा रक्तं षडङ्घ्रिगणशामसुलुब्धकर्णम् अग्रे वृकानसुत्रिपो विगणय्ययान्तं पृष्ठे मृगं मृगयलुब्धकवाणभिन्नम् अस्यार्थः सुमनः सधर्मणां स्त्रीणां शरण आश्रमे पुष्यमधुगन्धवत्क्षुद्रतमं काम्यकर्म विपाकजं कामसुकलवं जह्योपस्थ्यादि विचिन्वन्तं मिथिनिभूय तदविनिवेशितमनसं षडङ्घ्रिगण सामगीता वदति मनोहरवनितादि जनालापेष्वति तरामतिप्रलोभितकर्णमग्रे वृकयूथवदात्मना आयुर्हरतो होरात्रान्तान् कालल्लव विशेषान्न विगणय्य ग्रीषु व्यरन्तं पृष्ठत एव परोक्षमनुप्रवृत्तो लुब्धक कृतान्तोऽन्तःसरेण यं ह्य परा विद्यते तमिममात्मानमहो राजन् भिन्नहृदयं द्रष्टुमर्हसीति सत्वं विचक्ष्य मृगचेष्टितमात्मनोऽन्तसे चित्तं नियच्छर्दि कर्णध्वनिं च चित्ते जय्यङ्गनाश्रमसत्तमयूथगाथं प्रीणीहं शरणं विरमक्रमेण राजोवाच सुतमन्यक्षितं ब्रह्मन् भगवान् यदभाषत नितज्जानन्त्युपाध्यायाः किं न ब्रूयुर्विदुर्यदि संशयोऽत्र तुमे विप्र संच्छिन्नस्तत्कृतो महान् ऋषयोऽपि मुह्यन्ते यत्र नेन्द्रियवृत्तयः कर्माण्यरवते येन पुमान्यव्यायतम् अमूत्राण्येन देहेन जुष्टानि स यदश्नुते इति वेदविदां वादः श्रूयते तत्र तत्र कर्म यत् क्रियते प्रोक्तं परोक्षं न प्रकाशते नारद उवाच येनैव रवते कर्म तेनैवामुत्र तत्पुमान् भुङ्क्ते ह्यव्यवधानेन लिङ्गेन मनसा स्वयं शयानाम्यमुत्सृज्य श्वसन्तं पुरुषो यथा कर्मात्मन्याहितं भुङ्क्ते तादृशेनेतरेण वा मम ते मनसा यद्य दशावहमिति ब्रुवन् गृह्णीया तत्पुमान् राद्धं कर्म येन पुनर्भवः यथा नोमीयते चित्तमुभयैरिन्द्रियैहितैः एवं प्राग्देहजं कर्म लक्ष्यते चित्तवृत्तिभिः नानुभूतं क्वचानेन देहेन दृष्टमश्रुतं कदाचिदुपलभ्येत यद्रूपं यादृगातं मनि तेन स्य तादृशं राजं लिङ्गिनो देयसम्भवन् श्रद्धस्वानुभूतोऽर्थो न मनः प्रष्टुमर्हति मन एव मनुष्यस्य पूर्वरूपाणि शंसति भविष्यतः भद्रं ते तथैव न भविष्यतः अदृष्टमश्रुतं चात्र क्वचिन्मनसि दृश्यते यथा तथा नुमन्तव्यं देशकालक्रियाश्रयं सर्वे क्रमानुरोधेन मनसीन्द्रियगोचराः आयन्ति वर्गशो यान्ति सर्वे समनसो जनाः सत्त्वैकनिष्ठे मनसि भगवत्पार्श्ववर्तिनि तमश्चन्द्रमसि वेद मुपरज्यावभाष्यते नाहं ममेति भावोऽयं पुरुषेभ्यवधीयते यावद्बुद्धिमनोक्षार्थ गुणभ्यो ह्यनादिमान् सुप्तिमूर्छोपतापेषु प्राणायन विघाततः नियते हामिति राज्ञानं मृत्युप्रज्वारयोरपि गर्भे बाल्ये पुष्कल्या देकादशविधं तदा लिङ्गं नो दृश्यते योनः कुवां चन्द्रमसो यथा अर्थे या विद्यमानेऽपि संसृतिर्न निवर्तते ध्यायतो विषयानस्य स्वप्नेनार्थागमो यथा एवं पञ्चविधं लिङ्गं त्रिविध षोडशविस्तृतं
एष चेतनया युक्तो जीव इत्यभिधीयते अनेन पुरुषो धिया नुपादत्ते विमुञ्चति हर्षं शोकं भयं दुःखं सुखं चानेन विन्दति यथा तृणजलोक्येयं नापयात्यपयाति च न त्यजेन्म्रियमाणोऽपि प्राग्देहाभिमतिं जनः यावदन्त्यं न विन्देत व्यवधानेन कर्मणां मन एव मनुष्येन्द्र भूतानां भवभावनं यदाक्षिश्चरितान् ध्यायन् कर्मणि चिनुते सकृते सति कर्मणि विद्यायां बन्धः कर्मणि नातं मनः अतस्तदपवादार्थं भज सर्वात्मना हरिं पश्यंस्तदात्मकं विश्वं स्थित्युत्पत्त्यव्ययायतः मैत्रेय उवाच भागवतमुख्यो भगवान् नारदो हंसयोर्गतिं प्रदर्श्य हैयमुमामन्त्र्य सिद्धलोकं ततो गमत् भागवतमुख्यो भगवान् नारदो हंसयोर्गतिं प्रदर्श्य यमुमामन्त्र्य सिद्धलोकं गतो गमत् प्राचीन बर्हिराजर्षि प्रजासर्गाविरक्षणे आदिश्य पुत्रान्नगमत् तपसे कपिलाश्रमं तत्रैकाग्रमना वीरो गोविन्दचरणाम्बुजं विमुक्तसङ्गोऽनुभजन् भक्त्या तत्साम्यतामगात् एतदध्यात्मपारोक्ष्यं गीतं देवर्षिणा नग यश्रावयेत्यशृणुयात् सलिङ्गेन विमुच्यते एतन्मुकुन्द यशसा भुवनं पुनानं देवर्षिवर्यमुखने स्थितमात्मशोचं यः कीर्त्यमानमधिगच्छति पारमेष्ठ्यं नास्मिन् भवे भ्रमति मुक्तसमस्तबन्धः अध्यात्मपारोक्ष्यमिदं मयाधिगतमद्भुतम् एवं स्त्रियाश्रमपुंसश्छिन्नो मूत्र च संशयः अध्यात्मपारोक्ष्यमिदं मयाधिगतमद्भुतम् एवं स्त्रियाश्रमपुंसश्छिन्नो मूत्र च संशयः। ओम जय जय श्रीमद्भागवते महापुराणे परमसंहितायां चतुस्कन्धे विदुरमैत्रसंवादे प्राचीनबर्हिर्नारदसंवादो नामैकोनत्रिंशोऽध्यायः।